बायते कलशोऽयः ये गच्छन्ति तेषां यावत् पूजां करोमि तावत्तं सुप्रभवन्तु प्रसन्नो भव सुप्रसन्नो भव वरदो भवन्तु पाद्यम् अर्घ्यम् आत्मनेयं तत्सहितं सुदर्शनं लेपनं चन्दनं सिन्दूरम् अभिरचनम् अक्षतान् जेवान् तिनान् पुष्पाणि नैवेद्यं दक्षिणाद्रव्यं यज्ञोपवीतं सुपारि भूमिफलं समर्पयामि श्री बायते कलशदाभ्यो नमो नमः ल त्यसमा इन्द्रको पनि पूजा गरिदिनु है गरिदेऊ पूजा गरिदेऊ ओम त्राता रमिन्द्र रमिन्द्र हवे हवे सुर निन्द्र महावयामि सकं स्वस्ति नो धातेन्द्रः भनी पूजा गरे ओम भो इन्द्र पूजितोसि क्षमस्व भयो अब त्यसपछि उ त्यो ईशान कलशलाई पनि त्यहीबाट पूजा गर्न मिल्छ गर्दै ओम ईशान कलश यावत् पूजां करोमि तावत् स्थिराः भवन्तु प्रसन्नाः भवन्तु वरदाः भवन्तु पाद्यम् अर्घ्यम् आधुर्यं पञ्चामृतं सुवैष्णवं लेपनं चन्दनं सिन्दूरम् अभिरचनम् अक्षतां जेवान् तिनान् पुष्पाणि समर्पयामि ओम ईशान कलशदेवताभ्यो नमो नमः ब्रह्माजीको पनि पूजा गरिदेऊ ओम ब्रह्म जिज्ञानं पठनं पठिता विस्मतः सुरशब्देन आवास सुबद्धाकुमा अस्यस्तः सतश्च योनिं सतच्च विवः ओम भू ब्रह्मणः पूजितोसि क्षमस्व त्यसमै गौरीको पनि पूजा गर्दै भन्छ गौरीको पनि पूजा गर्दै ओम श्री सत्य लक्ष्मी चपत्या गौरात्रि पार्थिन सुतानि रुकुमस्न व्याप्तं एकीनां श्लोकं महिखानां भो गौरी गसत् यतिष्ठ यावत् पूजां करोमि तावत्तं शुद्धो भव सुप्रसन्नः वरदा भवः आसनः पाद्यम् अर्घ्यम् आचमनीयं पञ्चामृतं सुवैष्णवं उपवीतं वस्त्रं सौभाग्यद्रव्यम् इदं लेपनं चन्दनं सिन्दूरम् अभिरचूर्णम् अक्षतां जीवान् तिनान् रक्तपुष्पाणि ध्रुवान् पुरान् फलं मोदकां समर्पयामि श्री गौरी नमः भो गौरी पूजितोसि क्षमस्व भनी अब धूप दीप गर्दिनी ल बाबु जाऊ यतै